Hello guys, welcome to Unstoppable Ayurved YouTube channel. अथातो रसभेदीयमध्यायं व्याख्यास्यामः। इतिहासमाहुरात्रेयादयो महर्षयः क्ष्माम्भोग्निक्ष्माम्बुतेजः खवायवाग्निनिलगो निलैः द्वयोल्बणैः क्रमाद्भूतेर्मधुरादिरसोद्भवः तेषां विद्धाद्रसंस्वादुं यो वक्त्रमनुलिम्पति आस्वाद्यमानो देहस्यर्लादनोक्षप्रसादनः प्रियः पिपीलिकादीनाम् अम्लः क्षालयते मुखम् हर्षणो रोमदन्तानामक्षिभुवनिकोचनः लवणः छन्दयत्यास्यम् कपोलगलदाहकृत् तिक्तो विशदयत्यास्यम् रसनं प्रतिहन्ति च उद्वेजयति जिह्वाग्रम् कूर्वंश्चीमचिमां कटुः स्रावयत्यक्षिणासास्यम् कपोलो दहतीव च कषायो झडयेत् जिह्वां कण्ठस्रोतो विबन्धकृत् रसानामिति रूपाणि कर्माणि मधुरो रसः आजन्मसाज्ञात् कुरुते धातूनां प्रबलं बलम् बालवृद्धक्षतक्षीण वर्णकेशेन्द्रियोजसाम् प्रशस्तो बृंहणं कण्ठ्यः तन्यसन्धानकृद्गुरुः आयुष्यो जीवनः स्निग्धः पित्ता नीलविशापहः कुरुतेत्युपयोगेन समेधः श्लेष्मजान् गदान् स्थौल्याग्निसादसन्न्यास मेहगण्डार्बुदादिकान् अम्लोऽग्निदीप्तिकृत्स्निग्धो हृद्यः पाचनरोचनः उष्णवीर्यो हिमस्पर्शः प्रीणनः क्लेदनो लघुः करोति कफपित्ताशं मूढवातानुलोमनम् सोऽत्यभ्यस्तस्तनुः कुर्याच्छैथिल्यं तिमिरं भ्रमम् कण्डुपाण्डुत्वविसर्प शोफविस्फोटतृज्वरान् लवणः स्तम्भसङ्घातबन्धविद्मापनोऽग्निकृत् स्नेहनः स्वेदनस्तीक्ष्णो रोचनश्छेदभेदकृत् स्तोतियुक्तोऽस्रपवनं खलतिम्पलितं बलिम् त्रुट्कुष्ठविषविसर्पान् जनयेत् क्षपयेत् बलम् तिक्तः स्वयमरोचिष्णुररुचिं कृमितृग्विषम् कुष्ठमूर्च्छाज्वरोत्क्लेश दाहपित्तकफाञ्झयेत् क्लेदमेदो वशामज्जशकृद्मूत्रोपशोषणः लघुर्मेध्यो हिमोरुक्षः स्तन्यकण्ठविशोधनः धातुक्षयानिलव्याधिनति योगात् करोति सः कटुर्गलामयो दर्दकुष्ठालसकशोपजेत् व्रणावसादनः स्नेहमेदः क्लेदोपशोषणः दीपनः पाचनो रुच्यः शोधनोन्नस्य शोषणः छिन्नति बन्धान् स्रोतांसि विवृणोति कफापहः कुरुते सोति योगेन तृष्णां शुक्रबलक्षयम् मूर्च्छामाङ्कुचनं कम्पं कटिपृष्ठादिषु व्यथाम् कषायः पित्तकफः गुरुरस्त्रविशोधनः पीडनो रोपणः शीतः क्लेदमेदो विशोषणः आमसंस्तम्भनो ग्राहि रुक्षोति त्वक्प्रसादनः करोति शीलितः सोति विष्टम्भाद्मानरद्रुजः त्रुट्काश्यपौरुषभ्रंश स्रोतो रोधमलग्रहान् मधुरं श्लेष्मलं प्रायो झीणाच्छालीयवदृते मुद्गात् गोधूमतः क्षोद्रात् सीताया झाङ्गलामिषात् प्रायोम्लपित्तजननं दाडिमामलकादृते अपथ्यं लवणं प्रायश्चक्षुषोऽन्यत्र सेन्धवात् तिक्तं कटु च भूयिष्ठमवृष्यं वातकोपनम् ऋते मृतापटोलिभ्यां शुण्ठीकृष्णारसोनतः कषायं प्रायशः शीतं स्तम्भनं चाभयां विना रसः कट्वं ललवणा वीर्येणोष्णायथोत्तरम् तिक्तः कषायो मधुरस्तद्वद्देव च शीतलः तिक्तः कटुः कषायश्च रुक्षाबद्धमलास्तथा पट्वं लमधुरः स्निग्धः शुष्टविण्मुत्रमारुतः पटोः कषायस्तस्माच्च मधुरः परमं गुरुः लघुरम्लः कटुस्तस्मात् तस्मादपि च तिक्तकः।